ॐ श्रीलक्ष्मी अष्टोत्तरशतनामावलिः। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मायै नमः। ॐ पद्मायै नमः। ॐ शुचये नमः। ॐ स्वाहायै नमः। ॐ स्वदायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मयै नमः। ॐ लक्ष्म्यै नमः। ॐ नित्यपुष्पायै नमः। ॐ विभावर्यै नमः। ॐ आदित्यै नमः। ॐ दित्यै नमः। ॐ दीप्तायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्षै नमः। ॐ कमलसम्भवावै नमः। ॐ अनुग्रहप्रद्यायै नमः। ॐ बुद्ध्ययै नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमृतायै नमः। ॐ दीप्तायै नमः। ॐ लोकशोकविनाशिनै नमः। ॐ धर्मनीलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्षै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवावै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादाभिमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजननै नमः। ॐ पुष्यै नमः। ॐ शिवायै नमः। ॐ शिवाकर्यै नमः। ॐ सत्यै नमः। ॐ विमलायै नमः। ॐ विश्वजनन्यै नमः। ॐ तुष्ट्रै नमः। ॐ दारिद्र्यनाशनै नमः। ॐ प्रीतिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुक्लमाल्याम्बरारै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनिलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदाराङ्गै नमः। ॐ हरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ सिद्ध्यै नमः। ॐ स्त्रैणसौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ द्रपवेश्मगतानन्दायै नमः। ॐ वरलक्ष्म्यै नमः। ॐ वसुप्रदायै नमः। ॐ शुभायै नमः। ॐ हिरण्यप्राकाराय नमः। ॐ समुद्रतनयायै नमः। ॐ जयायै नमः। ॐ मङ्गलायै नमः। ॐ विष्णुवक्षस्थलस्मितायै नमः। ॐ विष्णुपत्यै नमः। ॐ प्रसन्नाक्षै नमः। ॐ नारायणसमाश्रितायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रविनिवारिण्यै नमः। ॐ नवदुर्गायै नमः। ॐ महाकाल्म्यै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ त्रिकालज्ञानसम्पन्नायै नमः। ॐ भुवनेश्वर्यै नमः। इति श्रीलक्ष्मी अष्टोत्तरशतनामावलिः। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातः महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मी नमोऽस्तु ते। महालक्ष्यष्टकं स्तोत्रं यः परद्भक्तिमान् नरः सर्वसिद्धिव्याप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः परे नित्यं धनधान्यसमन्वितः। त्रिकालं यः परे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। इति श्रीमहालक्ष्म्यष्टकं सम्पूर्णम्।